प्यारे भक्तों, हिंदू धर्म शास्त्रों में शुक्रवार का दिन धन से संबंधित सभी प्रकार की समस्याओं को दूर करने के लिए जाना जाता है, क्योंकि यह दिन माता लक्ष्मी को समर्पित है। माँ लक्ष्मी धन की देवी के रूप में इस संपूर्ण संसार में पूजी जाती हैं। माता लक्ष्मी जिस पर अपनी कृपा दृष्टि एक बार रख दे, उसका भाग्य चमक उठता है। आपके जीवन में पैसों को लेकर किसी भी प्रकार की कोई समस्या है तो वह आज माता लक्ष्मी के एक छोटे से मंत्र को जाप करने से दूर हो जाएगी, जो हम आपको सुनाने वाले हैं। इस मंत्र का जाप करने से आपके जीवन में हर तरफ से पैसा आने लगेगा। सभी प्रकार के कर्ज से मुक्त हो जाओगे। परिवार में पैसों की कमी के कारण कोई भी समस्या नहीं होगी। जीवन भर सुख के साथ अपना जीवन व्यतीत करोगे, किंतु यह सभी लाभ आपको तभी मिलेंगे जब आप इस मंत्र का 108 बार जाप करें। 108 बार के जाप से माता लक्ष्मी स्वयं आपके घर में वास करने लगेंगी। यदि किसी कारण से जाप करने में असमर्थ हैं या फिर आपके पास समय नहीं है तो आप इस मंत्र को प्रतिदिन अपने मोबाइल में लगाकर सुबह शाम जरूर चलाएं। ऐसा करने से भी आपको वही लाभ मिलेगा जो मंत्र को जाप करने से मिलता है। तो चलिए इस मंत्र की शुरुआत करते हैं। मम सर्वकार्याणि समाप्तिं कुरुतु, मां धनवान्तं कुरुतु। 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 मम सर्वकार्याणि समाप्तिं कुरुतु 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 मां धनवान्तं कुरुतु। मम सर्वकार्याणि समाप्तिं कुरुतु। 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 मां धनवान्तं कुरुतु। मम सर्वकार्याणि समाप्तिं कुरुतु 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 मां धनवान्तं कुरुतु। मम सर्वकार्याणि समाप्तिं कुरुतु। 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 मां धनवान्तं कुरुतु। मम सर्वकार्याणि समाप्तिं कुरुतु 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 मां धनवान्तं कुरुतु। मम सर्वकार्याणि समाप्तिं कुरुतु। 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 मां धनवान्तं कुरुतु। मम सर्वकार्याणि समाप्तिं कुरुतु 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 मां धनवान्तं कुरुतु। मम सर्वकार्याणि समाप्तिं कुरुतु। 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 मां धनवान्तं कुरुतु। मम सर्वकार्याणि समाप्तिं कुरुतु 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 मां धनवान्तं कुरुतु। मम सर्वकार्याणि समाप्तिं कुरुतु। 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 मां धनवान्तं कुरुतु। मम सर्वकार्याणि समाप्तिं कुरुतु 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 मां धनवान्तं कुरुतु।